नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीवेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः कर्मयोगमिति तृतीय अध्यायात् समुद्धृतः तृतीयः श्लोकः अहमत्र पठामि। श्रीभगवान् उवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम्। अथ श्लोकस्य पदच्छेदः। लोके अस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया अनघा ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम्। अथ श्लोकस्य अन्वयः। श्रीभगवान् उवाच अनघा अस्मिन् लोके साङ्ख्यानां ज्ञानयोगेन योगिनां कर्मयोगेन द्विविधा निष्ठा पुरा मया प्रोक्ता। अनन्तरं श्लोकस्य सारांशश्च। भगवान् अर्जुनं प्रति इत्थमुवाच भो पापरहित लोकेऽस्मिन् साङ्ख्यदर्शिनां ज्ञानयोगेन योगिवर्याणां कर्मयोगेन च द्विधा निष्ठा अस्तीति अहं पूर्वम् उक्तवान् खलु। धन्यवादः।